अग्रे अभ्यासं पश्यामः। सर्वेपि कृतवन्तः खलु? प्रायः सर्वेपि कुर्वन्ति, तथापि एकैकशः पृच्छामि अहम्। विनय महोदय। राम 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 भगिनी। राम राम राम। प्रश्नः अस्ति, उत्तरं किं भवति? इन्दुः कदा उदेति? इन्दुः रात्रौ उदेति। सम्यक्। चन्द्रिका कीदृशी वर्तते? चन्द्रिका प्रकाशः वर्धते। अस्तु, पश्यामः। कस्य प्रकाशः स्वकीयः? सूर्यस्य प्रकाशः स्वकीयः। सम्यक्। कस्य प्रकाशः परकीयः? चन्द्रिकायाः प्रकाशः परकीयः। भूमिं परितः कः प्रदक्षिणं करोति? भूमिं परितः इन्दुः प्रदक्षिणं करोति। सम्यक्। अधुना वयम् उत्तराणि पश्यामः। इन्दुः रात्रौ उदेति। सम्यक्। चन्द्रिका कीदृशी अस्ति? चन्द्रिका शीतला आह्लादकरी च वर्तते। सूर्यस्य प्रकाशः स्वकीयः। सूर्यस्य प्रकाशः कस्य प्रकाशः स्वकीयः? सूर्यस्य प्रकाशः स्वकीयः। अग्रे कस्य प्रकाशः परकीयः इति प्रश्नः। चन्द्रस्य प्रकाशः परकीयः। भूमिं परितः प्रदक्षिणं कः करोति? चन्द्रः भूमिं परितः प्रदक्षिणं करोति। उत्तराणि सम्यक् दत्तानि विनय महोदय, धन्यवादः। शंकरनारायण महोदय। राम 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 भगिनी। राम राम राम। चन्द्रस्य बिम्बं कदा पूर्णं भवति? पूर्णिमायां चन्द्रस्य बिम्बं पूर्णं भवति। सम्यक्। अग्रिमं भवानेव प्रश्नं पठतु महोदय। चन्द्रस्य कति कलाः सन्ति? उत्तरं। चन्द्रस्य 16 कलाः सन्ति। सम्यक्। ईश्वरः शीर्षे कां वहति? ईश्वरः शीर्षे चन्द्रस्य कलां वहति। सम्यक्। चन्द्रस्य कला कदा न दृश्यते गगने? अमावास्यां चन्द्रस्य कला न दृश्यते गगने। सम्यक्। के परमेश्वरस्य प्रियाः भवन्ति? ये साधु कर्म कुर्वन्ति ते परमेश्वरस्य प्रियाः भवन्ति। सम्यक् महोदय, धन्यवादः। अधुना उत्तराणि पश्यामः। पूर्णिमायां चन्द्रस्य बिम्बं पूर्णतया दृश्यते। अग्रिमं 16 कलाः सन्ति। चन्द्रस्य कति कलाः? 16 कलाः सन्ति। शीर्षे ईश्वरः शीर्षे कां वहति? ईश्वरः शीर्षे चन्द्रस्य कलामेकां वहति। कला कदा न दृश्यते? अमावास्यायाम्। अत्र अवधानं यच्छन्तु। अमावास्याम् इति न, अमावास्यायां, लतायाम्। अमावास्या इति स्त्रीलिङ्गः, अतः अमावास्यायां चन्द्रस्य न कापि कला दृश्यते गगने। अग्रे
के परमेश्वरस्य प्रियाः भवन्ति। ये साधुकर्म कुर्वन्ति ते परमेश्वरस्य प्रियाः भवन्ति। अस्तु, अग्रे गच्छामः। अधोलिखितानां पदानाम् अन्तं लिङ्गं विभक्तिं वचनं च लिखत। श्रीनिवास राजारामन् महोदय। राम राम राम। रात्रौ इति शब्दस्य अन्तं ईकारान्त ईकारान्त स्त्रीलिंग शब्दः रात्रौ सप्तमी विभक्ति एकवचनं। सम्यक्, इतोपि एकं वदतु। दिने दिन शब्दः अन्तः पुल्लिङ्गः वा स्त्रीलिङ्ग, कः लिङ्ग अन्तः? पुल्लिंग शब्दः अकारान्त पुल्लिंग शब्दः तृतीया विभक्ति दिने सप्तमी विभक्ति एकवचनं। सम्यक्, पुल्लिङ्गः वा नपुंसकलिङ्गः वा इति अनन्तरं पश्यामः। अस्तु, अग्रे। विदु शब्द उकारान्त विदु शब्दः विदु पुल्लिंग शब्दः विदोः अस्तु अस्तु, पश्यामः, अनन्तरं पश्यामः। अस्तु, प्रवीण कुलकर्णी महोदय। पूर्णिमायाम् अकारान्तः स्त्रीलिङ्गः सप्तमी एकवचन। गगने अकारान्तः नपुंसकलिङ्गः सप्तमी एकवचन। एकवचनम् इति वक्तव्यं। नेत्रे अकारान्तः नपुंसकलिङ्गः प्रथमा वा द्वितीया द्विवचनम्। अस्तु, प्रियदर्शिनी भगिनी। रवेः इकारान्त पुल्लिंग शब्दः रवि शब्दः पंचमी अथवा षष्ठी विभक्तिः एकवचनम्। सम्यक्, चन्द्रिकायाः आकारान्त स्त्रीलिंग शब्दः पंचमी अथवा षष्ठी विभक्तिः एकवचनम्। सम्यक्, ते तत् शब्दः कः अन्तः? दकारान्त पुल्लिंग तत् शब्दः तद् ते तानि विभक्तिः द्विवचनं। प्रथमा विभक्तिः द्विवचनं। प्रथमा पुनः द्वितीया विभक्तौ द्विवचनं। सम्यक्। अस्तु, इदानीम् उत्तराणि पश्यामः। इकारान्तः स्त्रीलिङ्गः सप्तमी विभक्ति एकवचनं रात्रौ इत्यस्य। दिने दिनम् इति नपुंसकलिङ्गः, पुल्लिङ्गः न, नपुंसकलिङ्गः। अकारान्तः नपुंसकलिङ्गः सप्तमी विभक्तिः एकवचनं। विधोः उकारान्तः पुल्लिङ्गः षष्ठी विभक्ति एकवचनम्। एकवारं सर्वम् अवलोकयन्तु। अत्र आकारान्तः, अकारान्तः न, पूर्णिमा इति आकारान्तः। अत्र क्वचित् पंचमी षष्ठी इत्यादि भवति, परन्तु मया
पाठस्य आधारेण एका एव विभक्तिः स्वीकृता। अस्तु, पर्यायपदानि। तत्र पाठे अपि इन्दुः इत्यस्य चन्द्रः इत्यपि अस्ति, विधुः इत्यपि उपयोगः कृतः। तत्र अन्यत् किं भवितुं शक्यते इति पश्यामः। शशी इति निशाकरः, निशा इत्युक्ते रात्रिः इति अर्थः, अत्रैव अस्ति पश्यन्तु। निशा इत्युक्ते रात्रिः, निशाकरः इति रात्रौ यः भवति, दिवाकरः सूर्यः, निशाकरः इन्दुः। निशां करोति इति निशाकरः। द्वितीयं रात्रिः, रात्रिः इत्यस्य निशा, रजनी, क्षपा। चंद्रिका, ज्योत्स्ना, कौमुदी। तत्र पाठेपि एतद्वयमपि निर्दिष्टमस्ति, कौमुदी ज्योत्स्ना इति। भूमिः, पृथ्वी, धरा, धरित्री। अत्र इतोपि पर्यायपदानि सन्ति। वसुन्धरा, अमरकोशः इति कश्चन किञ्चित् पुस्तकं, कश्चन ग्रन्थः। तत्र सर्वेषां पर्यायपदानि उपलभ्यन्ते, सर्वेषां शब्दानां पर्यायपदानि उपलभ्यन्ते। तत्र कानिचन मया स्वीकृतानि अत्र। शीर्षं, शिरः, मूर्धा, मस्तकम्। अग्रिमं नेत्रं, नयनं, चक्षुः, अक्षिः। गगनं, आकाशः, नभः, अम्बरम् इति पर्यायपदानि। कर्म, कार्यम् इति पर्यायपदम्। अत्र कर्मः, कर्मम् इति न भवति, कर्म इत्येव। विरुद्धार्थकपदानि। तत्र अहं प्रदर्शयामि। निर्मला भगिनी पठतु। नमस्ते भगिनी। नमस्ते भगिनी। स्वकीयः, परकीयः, प्रकाशः, अंधकारः, अंधकारः, कारः, अंधकारः। क्षीयते, वर्तते, वर्धते, महाप्राणः वर्धते। वर्धते। साधुः, दुष्टः, दुष्टः। गुणः, दोषः। सम्यक्। एकवारम् अवलोकयन्तु उत्तराणि। इतरवचनद्वयं लिखत। महोदय पठति वा? पठति। इन्दोः, इन्द्वोः, इन्दूनां। सम्यक्। शीर्षे
शीर्षयोः शीर्षेषु पूर्णिमायोः पूर्णिमासु सम्यक् सूर्ययोः सूर्याणां शीतला शीतले शीतलाः कलां कले कलाः गगने गगनयोः गगनेषु ये यः यौ। धन्यवादः महोदय। धन्यवादः। अत्र पश्यन्तु विभक्तेः इतरवचनेन सह का विभक्तिः इत्यपि ज्ञानं भवेत्। इन्दोः इति इन्दोः इन्द्वोः इन्दूनां षष्ठी विभक्तिः। शीर्षे शीर्षयोः शीर्षेषु इति सप्तमी विभक्तिः। पूर्णिमायाम् अत्रापि सप्तमी विभक्तिः। अग्रिमं सूर्यस्य षष्ठी विभक्तिः। शीतला शीतले शीतलाः अत्र प्रथमा विभक्तिः। कलां कले कलाः इति द्वितीया विभक्तिः। गगने गगनयोः गगनेषु इति सप्तमी विभक्तिः। ये इति अस्ति अत्र इतरवचनद्वयम् इति पृष्टम्, अतः यः यौ इति इतरवचनद्वयम्, अतः एतत् प्रथमा विभक्तिः अत्र अस्ति। अस्तु अग्रे गच्छामि। तत्र व्याकरणविशेषं लिखत इति किञ्चित् अस्ति। परितः इति यदा भवति तस्य व्याकरणविशेषः कः इति प्रश्नः अस्ति। भूमिं परितः चन्द्रः प्रदक्षिणं करोति इति पाठे वाक्यमस्ति। यद् परितः इति अव्ययम्, परितः इति अव्ययस्य योगे द्वितीया विभक्तिः भवति। यस्मिन् वाक्ये परितः इति शब्दः भवति तत्र सर्वत्र पूर्वपदस्य अथवा तदनन्तरं किम् अस्ति वाक्यं द्रष्टव्यं। तत्र तेन आधारेण तस्य शब्दस्य द्वितीया विभक्तिः भवति। अस्तु अग्रिमं एतानि वाक्ये योजयत। तथागत कुमार महोदय। एकक्षणम्। नमस्ते। वाक्यं पठतु महोदय। कक्षायां कापि छात्रा नास्ति। सम्यक्। अत्र का अपि कापि इति भवति सवर्णदीर्घसन्धिः। का अपि कापि कापि का इति एकवचनम्, अतः नास्ति इत्यपि एकवचने एव अस्ति। छात्रा नास्ति इति एकवचने अस्ति। अग्रिमं गृहं परितः वृक्षाः सन्ति। सम्यक्। अत्र पूर्वं पठितवन्तः खलु द्वितीया विभक्तिः भवति इति। परितः इति अव्ययस्य योगे द्वितीया विभक्तिः। परितः इति अत्र अस्ति, अतः गृहशब्दस्य द्वितीया विभक्तिः भवति, न तु वृक्षशब्दस्य। गृहम् इत्यस्य द्वितीया विभक्तिः। अग्रे अहं पठितुम् इच्छामि अत एव विद्यालयं गच्छामि। सम्यक्। अस्य वाक्यस्य अर्थं जानन्ति खलु? आम्, अहं पठितुम् इच्छामि, मम इच्छा अस्ति, पठनस्य इच्छा अस्ति, अत एव विद्यालयं गच्छामि। सम्यक्। अतः विद्यालयं गच्छामि। वृक्षः क्रमेण वर्धते। सम्यक्। वृक्षम् एकं बीजं स्थापयामः वयं, तत् किं भवति? क्रमेण अंकुरः उद्भवति, अनन्तरं शाखाः वर्धन्ते, अनन्तरं पुष्पं
फलम् इत्यादि प्राप्नुमः। अतः वृक्षः क्रमेण वर्धते, क्रमशः तस्य वर्धनं भवति इति अर्थः। वयं नेत्राभ्यां पश्यामः। सम्यक्। कर्णाभ्याम् इति भवति चेत् किं भवति? आकर्णामः। आकर्णयामः अथवा आकर्णयामः। शृणुमः। शृणुमः। आम्। श्रीकृष्णस्य नाम पुनः पुनः स्मरणीयम्। सम्यक्। पुनः पुनः, वारं वारम् इति अर्थः। भगवन् नाम स्मरणं परमं सुखं जनयति। आम्। धन्यवादः महोदय। एकवारम् अवलोकयन्तु। प्रश्नाः सन्ति चेत् तत्र चैट् मध्ये न कुर्वन्तु, Q&A क्वेश्चन आन्सर्स् यत्र अस्ति तत्रैव स्थापयन्तु। अन्ते वदामि। अग्रे रेखाङ्कितपदम् अवलम्ब्य प्रश्ननिर्माणं कुरुत। अन्नपूर्णा भगिनी। नमस्ते भगिनी। आम्। रात्रौ इन्दुः उदयते। इन्दुः कदा उदयते? सम्यक्। विधोः प्रकाशः स्वकीयः। कस्य प्रकाशः स्वकीयः? सम्यक्। विधोः अमूल्यम् आभरणं रात्रिः। विधोः कीदृशम् आभरणं रात्रिः? सम्यक्। अग्रे साई महोदय। नमस्ते। नमस्ते। नमस्ते भगिनी। नमस्ते। अग्रिमम्। परमेश्वरः नेत्राभ्यां जनानां व्यवहारं पश्यति। परमेश्वरः काभ्यां जनानां व्यवहारं पश्यति। सम्यक्। चंद्रिका शीतला वर्तते। चंद्रिका कीदृशी वर्तते? चंद्रस्य 16 कलाः सन्ति। चंद्रस्य कति कलाः सन्ति? एतदेकं गगने विधोः कला न दृश्यते। गगने विधोः कला न दृश्यते। कुतः विधोः कला न दृश्यते? गगने इति अस्ति, किं भवति? गगने विधोः कला न दृश्यते। कुतः विधोः कला न दृश्यते? कुत्र। कुत्र। ओके। कुत्र कदा? अस्तु, धन्यवादः। एकवारम् प्रश्नाः कथम् इति पश्यामः। रात्रौ इन्दुः उदयते। इन्दुः कदा उदयते? कस्य प्रकाशः? विधोः इति षष्ठी विभक्तिः, अतः कस्य इति प्रश्नः। अमूल्यम्, अत्र आभरणस्य विषये कथयन्तः सन्ति, अतः कीदृशम् आभरणम्? अग्रिमं परमेश्वरः नेत्राभ्यां जनानां व्यवहारं पश्यति। नेत्राभ्याम् इति द्विवचनम् अस्ति, अतः प्रश्नः अपि काभ्याम् इत्येव भवेत्। कथम् इत्यपि कदाचित् प्रश्नः भवितुं शक्यः, परन्तु काभ्याम् इति साधु। चंद्रिका शीतला वर्तते। शीतला इति विशेषणम्, अतः कीदृशी। शीतला इति स्त्रीलिङ्गे अस्ति,
तत्रापि कीदृशी, चन्द्रिका इति स्त्रीलिङ्गः, अतः कीदृशी। गगने विधोः कला न दृश्यते, कुत्र। यदा सप्तमी विभक्तिः भवति तदानीं प्रश्नः कुत्र इत्येव भवति। अत्रापि पश्यन्तु, अत्र रात्रौ इति यद्यपि सप्तमी विभक्तिः अस्ति, परन्तु अत्र समयः निर्दिष्टः। इन्दुः रात्रौ इति समयनिर्देशः अस्ति, अतः इन्दुः कदा इति प्रश्नः भवति। परन्तु अत्र कुत्र, गगने इति वाक्ये कुत्र इति प्रश्नः। अग्रिमं, चन्द्रस्य षोडश कलाः सन्ति। षोडश इति संख्यावाचकम्, अतः कति इति प्रश्नः। कति कलाः सन्ति। एतेषां धातुलकार पुरुषवचनानि लिखत। रविकिरण महोदय। उदेति। हाँ। उदेति एकवचनम्। उदितः उदन्ति। लट्लकारः प्रथमपुरुषः। धातुः उदितः उत्तु धातु। उत् इति उपसर्गः, इणुगतौ धातुः। ओके ओके। अस्तु, सन्ति। अस्ति स्तः लट्लकारः बहुवचनं प्रथमपुरुषः। धातुः न जानामि। अस्तु, पश्यति। पश्यति लट्लकारः प्रथमपुरुषः एकवचनं। धातु प्रथमं वक्तव्यं। दृश् धातुः, सम्यक्। दृश् धातु। लभते। लभते लट्लकारः प्रथमपुरुषः एकवचनं। लब् धातु। लब् धातुः, सम्यक्। अस्तु, इदानीम् उत्तराणि पश्यामः। उद् इति उपसर्गः, उदेति इति क्रियापदस्य उद् इति उपसर्गः इणुगतौ धातुः, अतः उदेति। लट्लकारः प्रथमपुरुषः एकवचनम्। एकवारं पश्यन्तु। अस्तु, अग्रे। मया अमरकोशः इति पूर्वं किञ्चित् उक्तं। तत्र पर्यायपदानि सन्ति। तत्र अद्य वयं केषाञ्चित् पदानां पर्यायपदानि पश्यामः। तत्र श्लोकरूपेण पर्यायपदानि निर्दिष्टानि अमरकोशे। अहम् एकैकां पङ्क्तिं पाठयामि, अनुवदन्तु। येषाम् अवकाशः न लब्धः तेषामेव। मुरलीधर महोदय। मुरलीधर महोदय। मुरली श्रूयते वा मया? आं, श्रूयते। अहं पाठयामि।
निशा निशीथिनी रात्रिः निशा निशीथिनी रात्रिः निशा त्रियाम् एकवारमेव पर्याप्तं त्रियामाक्षणदाक्षपा त्रियामा सम्यक् त्रियामा क्षणदाक्षपा त्रियामाक्षणधापप क्षप अस्तु पुनः एकवारं पाठयामि हा निशा निशीथिनी रात्रिः निशा निशीथिनी रात्रिः त्रियामाक्षणदाक्षपा स्त्रियामाक्षणधाक्षपा क्षणदा इति अल्पप्राणः क्षणदाक्षपा अत्र रात्रिः इति विभागं कुर्मः चेत् त्रियामा इति भवति सम्पूर्णं मिलित्वा पठामः चेत् निशा निशीथिनी रात्रिस्त्रियामाक्षणदाक्षपा इति भवति। अस्तु अस्तु अत्र कथं निशा निशीथिनी रात्रिः त्रियामा क्षणदा क्षपा इति एतानि रात्रिः इत्यस्य पर्यायपदानि। एतेषाम् उपयोगं वयं गुड नाइट इति यदा सन्देशं प्रेषयामः तत्र शुभरात्रिः शुभनिशा निशीथिनी सुक्षपा सुक्षणदा सुत्रिमा सुत्रियामा इति वयं प्रयोक्तुं शक्नुमः। अग्रिमम् अय्यर महोदय प्रायः नास्ति। महोदय सुनील भार्गव महोदय नभोऽन्तरिक्षं गगनं नमो अन्तरिक्षं गगनं नभोऽन्तरिक्षं गगनं नमो अन्तरिक्षं गगनम् अनन्तं सुरवर्त्मखम् अनन्तं वर्त्मखम् वर्त्मखम् सम्यक्। अत्र पश्यन्तु नभः अन्तरिक्षं गगनम् अनन्तं सुरवर्त्मखम् इति आकाशस्य पर्यायपदानि। अग्रे ज्योत्स्ना अथवा चंद्रिका इत्यस्य कथमिति मोहिनी भगिनी चंद्रिका कौमुदी ज्योत्स्ना चंद्रिका कौमुदी ज्योत्स्ना सम्यक्। अत्र त्रीणि पर्यायपदानि सन्ति चंद्रिका कौमुदी ज्योत्स्ना इति। सर्वेपि स्त्रीलिङ्गशब्दाः एव। अग्रिमम् शांता भगिनी हिमांशुश्चन्द्रमाश्चन्द्रः हिमांशुश्चन्द्रमाश्चन्द्रः इन्दुः कुमुदबान्धवः इन्दुः कुमुदबान्धवः विधुः सुधांशुः शुभ्रांशुः विदुः सुधांशुः शुभ्रांशुः
ओषधीशो निशापतिः। ओषधीशो निशापतिः। धन्यवादः भगिनी। धन्यवादः भगिनी। अत्र बहूनि नामानि सन्ति इतोपि चन्द्रस्य। कानिचन अत्र मया दत्तानि। हिमांशुः, चन्द्रमाः, चन्द्रः, इन्दुः, कुमुदबान्धवः, विधुः, सुधांशुः, शुभ्रांशुः, ओषधीशः इति। ओषधीनाम् ईशः। ओषधिः इत्युक्ते औषधसस्यानि। निशापतिः, निशापतिः, निशाकरः इत्यपि अस्ति। एतानि चन्द्रस्य पर्यायपदानि। एतद् भवतां पुस्तके अपि अस्ति। इदम् अवधेयम्। त्वां परितः, परितः इति अव्ययम्। परितः इति अव्ययस्य योगे द्वितीया विभक्तिः भवति। उदाहरणार्थं गुरुं परितः छात्राः सन्ति। भूमिं परितः चन्द्रः भ्रमति। यत्र अभितः परितः इति अव्ययं भवति तत्र सर्वत्र द्वितीया विभक्तिः भवति। तत्र एकं सूत्रं वार्तिकम् अस्ति। अभितः परितः समयानिकषा हा प्रतियोगे इति। अभितः परितः समया निकषा हा प्रति इति षट् अव्ययानि यदा भवन्ति तदानीं द्वितीया विभक्तिः भवति। अभितः उभयतः इत्यस्य समानः अर्थः। परितः छात्रं परितः, वृक्षं परितः, अराउंड इति अर्थः। समयानिकष, समयानिकष उभयोः अपि सामीप्यम् इति अर्थः। समीपे, नियर् इति अर्थः। हा, हा देवदत्तं, हा कृष्ण इति आश्चर्यसूचकम्। प्रति, तत्र किञ्चन वाक्यम् अस्ति। बुभुक्षितं प्रति, बुभुक्षितं न प्रतिभाति किञ्चित्। यस्य बुभुक्षा अस्ति तं किमपि वदामः चेत् सः न अवगच्छति इति अर्थः। एतद् भवतां ज्ञानार्थम् उक्तवती। अग्रिमं योग्यविभक्तिप्रयोगं कृत्वा रिक्तस्थानानि पूरयत। तत्र अभ्यासः दत्ताः आसन्। परितः डैश् परितः गोपिकाः नृत्यन्ति। श्रीकृष्णः इति तत्र आवरणे अस्ति। अतः श्रीकृष्णं परितः गोपिकाः नृत्यन्ति। शर्करा इति आवरणे अस्ति। शर्करां परितः पिपीलिकाः सन्ति। देवालयः, देवालयं परितः पुष्पवाटिका शोभते इति अस्य अभ्यासः। एवं इन्दुः इति पाठस्य अभ्यासाः अत्र समाप्ताः।